श्रीमात्पङ्कज विष्टरौ हरिहरौ वायुर्महेन्द्रो नलः चन्द्रो भास्कर वित्तपाल वरुणाः धर्माधिरा चिन्तामणि कौस्तुभः स्वामी शक्तिधरस्तु लाङ्गलधरः कुर्वन्तु नो मङ्गलम् गौरी श्रीरदितिश्च कद्रुसुभगा भूतिः सुपर्णी शुभा सावित्री तु सरस्वती वसुमती द्रौपद्यहल्या सती स्वाहा जाम्बवती सुरुक्मभगिनी दुःस्वप्नविध्वंसिनी कुर्वन्तु नो मङ्गलम् नेत्राणां प्रीतयं शिवं पशुपते अग्नित्रयं पावनं यत्तद्विष्णुपदत्रयं त्रिभुवनं ख्यातं चरामत्रयं गङ्गावाहपथत्रयं सुविमलं वेदत्रयं ब्राह्मणं सन्ध्यानां त्रितयं द्विजैः सुविहितं कुर्वन्तु नो अश्वत्थो वटवृक्षः चन्दनतरुः मन्दारकल्पद्रुमौ जम्बूनिम्बकदम्बचूतलरलाः वृक्षाश्च ये क्षीरिणः सर्वे फलसंयुताः प्रतिदिनं विभ्राजनं राजते रम्यं चैत्ररथं च नन्दनवनं कुर्वन्तु नो मङ्गलम् सनकः सनन्दनतरु व्यासो वसिष्ठो भृगुः जाबालिर्जमदग्निकच्छजनकाः गर्गोऽङ्गिरा गौतमः मान्धाता ऋतुपर्णवैनसगरा धन्यो दिलीपो नलः पुण्यो धर्मसुतो ययाति नहुषौ कुर्वन्तु नो मङ्गलम् ब्रह्मा वेदपतिः शिवः पशुपतिः सूर्यश्च चक्षुष्पतिः शक्रो देवपतिर्यमः पितृपतिः स्कन्दश्च सेनापतिः
च जगता वायुः पतिः प्राणिना इत्येते पतयः समेत्य सततम् कुर्वन्तु नो मङ्गलम् गङ्गा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयूर्महेन्द्रतनया चर्मण्वती वेदिका क्षिप्रावेर्प्रवती महासुरनदी ख्याता सहिताः कुर्वन्तु नो मङ्गलम् लक्ष्मी कौस्तुभ पारिजात कुसुमाः धन्वन्तरीश्चन्द्रमाः गावः कामदुघाः सुरेश्वरगजो रम्भादिदेवाङ्गनाः अश्वसप्तमुखः सुधा हरिधनुः शङ्खो विषञ्चाम्बुधेः रत्नानीति चतुर्दश प्रतिदिनं कुर्वन्तु नो इत्येतद्वरमङ्गलाष्टकमिदं पापौघविध्वंसनं पुण्यं सम्प्रतिकालिदासकविना विप्रप्रबन्धीकृतं यः शृणुयात् समाहितमनाः नित्यं पठेत् भक्तिमान् गङ्गासागरसङ्गमे प्रतिदिनं प्राप्नोत्यसौ मङ्गलम्।